Hari Om Namaste. Let us chant Srimad Bhagavad Gita, second chapter, Sankhya Yogaha, Shlokas 63 and 64. Krodhat bhavati sammohaha, sammohat smriti vibhramaha, smriti bhramshat buddhinashaha, buddhinashat pranashyati. Ragadvesha viyuktaistu विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति. क्रोधात् भवति सम्मोहः, क्रोधात् भवति सम्मोहः, सम्मोहात् स्मृतिविभ्रमः, सम्मोहात् स्मृतिविभ्रमः, स्मृतिभ्रंशात् बुद्धिनाशः, स्मृतिभ्रंशात् बुद्धिनाशः, बुद्धिनाशात् प्रणश्यति, बुद्धिनाशात् प्रणश्यति. रागद्वेषवियुक्तैस्तु, रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्चरन्, विषयानिन्द्रियैश्चरन् आत्मवश्यैर्विधेयात्मा, आत्मवश्यैर्विधेयात्मा प्रसादमधिगच्छति, प्रसादमधिगच्छति. हरिः ओम्.